वंदे सर्वलोकैकनाथं सचक्रं सकीतकुण्डलं सपीतवस्त्रं सरसीवेक्षणं सहारवक्षस्थलशोभितकुसुमं नमामि विष्णुं शिरसा चतुर्भुजं सचक्रं सकीतकुण्डलं सपीतवस्त्रं सरसीवेक्षणं सहारवक्षस्थलशोभितकुसुमं नमामि विष्णुं शिरसा चतुर्भुजं विष्णु विष्णु वशक्तारो भूतभव्यवक्त्रभो वपु श्रीमान हमें आत्मा महाद्रिद्रुतो आनंदो गोविंदो गोविदापति Paramahamsa
प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धा विभूतिं सुरभिं नमामि परमात्मिकां वाचां पद्मालयां पद्मां शुचिं स्वाहा सदां सुरां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अभिषिक्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहवरां बुद्धिं अनघां हरिवल्लभां अशोकाममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभां प्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां विद्धिरां विन्दुशीतलां आधारजननीं शिवां शिवकरीं विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियां भास्करीं देवनिलयां वरारोहां यशस्विनीं वसुन्धरां उदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं सौम्य शुभप्रदां रूपवेश्मकरानन्दां वरलक्ष्मीं वसुप्रदां हिरण्यप्राकारं समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुभक्षसरसितां विष्णुपत्नीं प्रसन्नाक्षीं नारायण महाकालीं ब्रह्म विष्णु शिवात्मिकां विकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं क्षीरसमुद्रराजतनयां श्रीरङ्गतामेश्वरीं दासीभूतसमस्तदेवपठितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां वां त्रैलोक्यपुष्पिणीं सरसितां वन्दे मुकुन्दप्रियां नमामि कमले कमलायताक्षी श्रीविष्णु कमलवासिनि विश्वमाता क्षीरोदधे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सरसां नमतां शरण्ये विकालज्ञोदग्रेटिकां शर्माशनिश्रेष्ठयां शरणं कृत्वा सर्वमाप्नोति यद्धरां कोटिजन्मदरिद्ररां भक्तिवान् पठे वत्सरमात्रकम् अष्टैश्वर्यमाप्नोति प्रान्तकाले पठे नित्यं सर्वदुःखोपशान्तये श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये विघ्नसुताय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वतिष्णवे स्मरणमात्रेण जन्म संसारबन्धना विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो मानशेषेण पावनानि च सर्वथा युधिष्ठिरशान्तरमं पुनरेवाभिभाषताम् युधिष्ठिर उवाच किमेकं दैवतं लोके किं मामेकं परायणं सुमन्तकं ममस्सन्तां प्राप्नुयुः मानवा शुभं को धर्म सर्वधर्माणां भवता परमो मतः निजकन्मुच्यते जयतो जन्म संसारबन्धना श्रीभीष्मोवाच जगत्रमुं देवदेवम् अनन्तं पुरुषोत्तमं सुवर्णाम सहस्रेण पुरुषः सततोदितः तमेव चर्चय नित्यं भक्त्या पुरुषमव्ययं ध्यायेत् सुवर्णमस्यं च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकापेक्षं सुवर्णित्यं सर्वलोकानां कीर्तिवर्धनं लोकनाथं महाभूतं सर्वभूतभवद्भवं देशमे सर्वतो महत्तेज परमं यो महद्ब्रह्म परमं यपरायणं सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेवैव क्षये लोकप्रधानस्य जगन्नाथस्य रूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मना ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विष्णोर्नाम सहस्रं च वेदव्यासो महाऋषिः छन्दो नित्यं शक्तिर्देवकिनन्दनः त्रिसामाहृदयं तस्मै विष्णुचन्द्रः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरुचितीर्थं देवकीनन्दनः षष्ठेति शक्तिः उद्भवः शोभनो देवैति परमो मन्त्रः श्रीकाकुलनन्दकी चक्रेति कीलकं नाट्यतन्वातुलाधरित्रस्य
विभूतिं सुरभिं नमामि परमात्मिकां वाचां पद्मालयं पद्मं शुचिं स्वाहां फलां सुलां धन्यां हिरण्मयीं विद्यां विभावने अतिचरितां वसुधां वसुधारिणीं नमामि कमलां कान्तां हरिवल्लभां अशोकामृतां कीर्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं प्रियां पद्महस्तां पद्माक्षीं पद्मश्रीधरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां जगां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरामिन्दुशीतलां आह्लादजननीं पुष्टीं शिवां शिवकरीं सनीं विमलां विश्वजननीं दृष्टिं दारिद्र्यनाशिनीं पुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियां भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं सुन्दरां उदारां हरिणीं हेमालिनीं गणराज्यकरीं सिद्धिं धैर्यसौम्यां शुभप्रदां प्रवेशलकानन्दां वरलक्ष्मीं वसुप्रदां स्वामिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुपक्षसरसिजां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसंस्थितां दारिद्र्यं देवीं सर्वोपद्रवारिणीं नवदुर्गां महाकालीं ब्रह्म विष्णुशिवासराजतनयां श्रीरङ्गरामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभोगीन्द्रगङ्गाधरां त्रैलोक्यकुटिम्बिनीं सरसजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षीं विष्णुर्कमलवासिनी विश्वमाता श्रीरोदजे कमलकोमलगर्भगौरीं लक्ष्मी प्रसीद सततं नमतां शरण्ये त्रिकालन्यो जपेत् विद्वान् सन्मासमितेन्द्रियः दारिद्र्यं सनं कृत्वा सर्वमाप्नोति यत्नता देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रतां द्वारे शतं श्रीमान् पठेत् वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेरैव भूतले दारिद्र्यमोचनं नाम सौत्रमपापरं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रतां कृत्वा विपुलान् भोगान् अन्ते सायुज्यमाप्नुयात् प्रातःकाले पठे नित्यं सर्वदुःखोपशान्तये पठस्य चिन्तये देवीं सर्वाभरणभूषिताम् इति श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम् शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये विघ्नं निघ्नं सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवै
మూర్తి మహామూర్తి దిక్తమూర్తిరమూర్తిమాన్ అనేకమూర్తిరవ్యక్తా శతమూర్తిధరానన ఏకో నైకో సమర్థం లోకబంధో లోకనాథో మాధవో భక్తవత్సల వర్ణవర్ణో హేమాంగో మహానీమానో లోకస్వామి లోకడోలు తేజో వృషో దుష్కర సర్వశక్తంబర చతుర్మూర్తి చతుర్బాహు చతుర్వ్యూహ చతుర్కటి చతురాత్మా
विद्यां सर्वकान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहां बुद्धिं हठकामनिवल्लभां अशोकां विहरदाते कलिसिद्धि सैन्य सौम्यां रूपप्रदां
परिग्रह